श्रीगुरुभ्यो नमः। हरि ओं श्री परमगुरुभ्यो नमः। हरि ओं श्रीमदानन्दतीर्थभगवत्पादाचार्येभ्यो नमः। हरि ओं। अथ तुलसीस्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मपालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाप्नुवन्ति। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवास्तत्र तत्र सन्निहितो हरिः। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवताः यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायणमनःप्रिये। राजद्वारे सभामध्ये संग्रामे शत्रुपीडने तुलसी स्मरणं कुर्यात् सर्वत्र विजयी भवेत्। तुलस्यमृतजन्मासि सदा त्वं केशवप्रिये। केशवार्थे चिनोमि त्वां वरदा भव शोभने। मोक्षैकहेतोर्धरणीधरस्य विष्णोः समस्तस्य गुरोः प्रियस्य आराधनार्थं पुरुषोत्तमस्य छिन्देदलं ते तुलसी क्षमस्व। कृष्यारम्भे तथा पुण्ये विवाहे चार्थसङ्ग्रहे सर्वकार्येषु सिद्ध्यर्थं प्रस्थाने तुलसीं स्मरेत्। यस्मरेत् तुलसीं सीतां रामं सौमित्रिणा सह विनिर्जित्य रूपून् सर्वान् पुनरायाति कार्यकृत्। या दृष्टा निखिलाघसङ्घसमनी सृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तान्तकत्रासनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदां तस्यै तुलस्यै नमः। खादन्मांसं पिबन्मद्यं सङ्गश्चन्यन्त्यजातिभिः सद्यो भवति पूतात्मा कर्णयोस्तुलसीधृताम्। चतुःकर्णमुखे चैकं नाभावेकं तथैव च शिरस्यैकं तथा प्रोक्तं तीर्थे त्रयमुदाहृतम्। अन्नोपरि तथा पञ्चभोजनान्ते दलत्रयम्। एवं श्रीतुलसीग्राह्या दशधा मङ्गलप्रदा। इति श्रीतुलसीस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।